ॐ श्री गणेशाय नमः। ॐ विष्णु विष्णु वसस्कार भूत भव्य भवत्प्रभु भूत्कृद भूतभाव भूतात्मा भूतभावनः भूतात्मा परमात्मा च मुक्तानां परमगतिः अव्ययः पुरुषः साक्षी क्षेत्रज्ञ क्षर एव च योगो योगविदान्नेता प्रधान पुरुषेश्वरः नरसिंह वापुषीमान् केशवः पुरुषोत्तमः सर्वः सर्व शिवस्ताणुर्भूतादिनिधिरव्ययः सम्भवो भावनभर्ता प्रभव प्रभुरेश्वरः स्वयंभू शम्भुरादित्य पुष्पारक्ष महासनः अनादिनिधनो धाता विधाता धातुरोत्तमः अप्रमेय हृषीकेश पद्मनाभमरप्रभु विश्वकर्मा मनस्वष्टा स्तविष्ट स्तविरध्रुवः आग्रह आग्रह शाश्वत कृष्ण लोहिताक्ष प्रतदनः प्रभृति स्त्रीक्रुधाम पवित्रं मंगलं पर ईशान प्राणदो प्राण ज्येष्ठ श्रेष्ठ प्रजापतिः हिरण्यगर्भ भूगर्भ माधव मधुसूदनः ईश्वर विक्रमी धन्वी मेधावी विक्रमक्रमः अनुत्तम दुरादक्ष कृतज्ञ कृतिरात्मन् सुरेश शरणं शर्मा विश्वरेता प्रजाभवः अहं सर्वसरो व्यालः प्रत्यय सर्वदर्शनः अज सर्वेश्वर सिद्धि सिद्धि सर्वाभिरच्युतः वृषकापिरामे आत्मा सर्वयोग विनिश्रुतः वशु वशु मना सत्य समात्मा समितः समः अमघ पुण्डरीकाख्य वृषकर्मा वृषाकृतिः रुद्र बहुशिरा बभ्रू विश्वयोनि शुचिश्रवः अमृतः शाश्वतस्थानो वरारोहो महातपः सर्वः सर्वविभवानो विश्वक्सेना जनार्दनः वेदो वेदो वेदाङ्गो वेदाङ्गो वेदवित्कविः लोकदक्ष सुरादक्षो धर्मादक्ष कृतकृतः चतुरात्मा चतुर्व्यूहश्चतुर्दष्टश्चतुर्भुजः भाजस्नि भोजनभुक्ता सहिष्णु जगतादिजः अनघो विजयो जेता विश्वयोनि पुनर्वसुः उपेन्द्र वामन प्रांशुर् अमघो शुचिरजितः अतीन्द्रिय संग्रशृङ्गो धूतात्मा नियमयमः वेदः वेदः सदा योगी वीरः माधव मधुः अतीन्द्रियो महामोयो महाक्षोभो महाबलः महाबुद्धि महावीर्यो महाशक्ति महाधृतिः अनिर्देश्य वपुषीमान् अमे आत्मा महाद्रिधु महेश्वास महीभर्ता श्रीनिवासं सतं गतिः अनिरुद्ध सुरानन्दो गोविन्द गोविन्दपतिः मिलिति दामनो हंस सुपन्न भुजगोत्तमः हिरण्यनाभ सुतपा पद्मनाभ प्रजापतिः अमृतः सर्वदुःसिंह सन्धाता सिद्धमानस्थिरः अर्जदुमर्शनशास्ता विश्वात्मा सुरार्यः गुरुः गुरुतमो धामा सत्य सत्य पराक्रमः निमिषे निमिषस्वागी वाचस्पति रुदारदिः अग्रणी ग्रामणी श्रीमान् न्यायो नेता समीरणः सहस्रमुद्धा विश्वात्मा सहस्रज्ञ सहस्रपात् आवर्तनो निवृत्तात्मा सवृत सम्प्रदनः अह सर्वतको बह्निर् अनली धरणीधरः सुप्रसाद प्रसन्नात्मा विश्वभुभुः सिद्धि संकल्प साधुर् जह्नु नारायण नरः। असंख्येय प्रमेयात्मा विशिष्ट शिष्ट कुशुचिः सिद्धार्थ सिद्ध संकल्प सिद्धिद सिद्धि साधनः वृषायि वृषः विष्णु वृषपर्वाभुसन्दरः वर्धमान वर्धमानश्च विविक्त श्रुतिसागरः सुभुज दुन्धर वाग्मी महेन्द्र वसुद वसुः नैकरूप बृहद्रूप शिपविष्ट प्रकाशनः ओजस्तेज द्युतिधरः प्रकाशात्मा प्रतापनः रुद्रषष्ठ क्षर मंत्र चन्द्रासु भास्कर द्युतिः अमृतांशु वृतभाबुर्भानु शशि बिन्दु सुरेश्वरः ओषधि जगत सेतु सत्य धर्म पराक्रमः भूतभाव्य भवन्नाथ पवन पावनो नलः कामः कामकृत्कान्तः कामः कामप्रद प्रभु योगादिकृत योगादिकृद्गावतो मेकमायो महाशनः आदुश्च व्यक्तरूपश्च सहस्रजिन्तनन्तजित् इष्ट विशिष्ट शिष्टेष्ट शिखण्डिनो सह वृषः क्रोधः कृत्कृता विश्वबाहु महीधरः अच्युतः प्रतितः प्राण प्राणद वासुवानुजः अपान निधिराष्टानं अप्रमित प्रतिष्ठितः स्कन्दो स्कन्दो धरो दूर्य वरदो वायुवाहनः वासुदेव बृहद्भानो आदिदेव पुरन्दरः अशोकस्तारणस्तार शूरशौरी जनेश्वरः अनुकूल शतावर्त पद्मी पद्मी निरीक्षणः पद्मनाभ रवीन्द्राक्ष पद्मगर्भ शरीरभूत महर्दिरुद्ध बुधात्मा महख्य गरुडध्वजः अतुल सुरभ भीमा समयज्ञ हरिः सर्वलक्षण्य लक्षण्य लक्ष्मीबाणस्मितञ्जयः विखरो रोहितो मार्गो हेतु दामोदरशः महीधरो महाभागो वेगवानमितासनः उद्धव खोबणदेव श्रीगर्भ परमेश्वरः करणं कारणं कर्ता विकर्ता गहन गुहः व्यवसाय व्यवस्थानं संस्थान स्थानध्रुवः परधि परमस्रष्ट दृष्ट पृष्ठ सुवेक्षणः राम विराम विरजो मार्गो नेयो नयो नयः वीरः शक्तिमतं श्रेष्ठा धर्म धर्म विरुत्तमः वैकुण्ठः पुरुष प्राण प्राणदः प्राणवपृथः हिरण्यगर्भ शत्रुघ्नो व्याप्तो वायुरुदक्षजः ऋतुसुदर्शनः कालः परमेष्टि परिग्रहः उग्र सर्वस्वरो दक्ष विश्राम विश्वदक्षिणः विस्तार स्थावरस्थाणु प्रमाण बीजमव्ययम् अर्थोऽनर्थो महाकोशो महाभोगो महाधनः अनिर्भिन्नस्तविष्टभ्यु धर्मयुपमहामखः नक्षत्र निमि नक्षेत्री क्षेमः क्षेमः समीहनः यज्ञ यज्ञ महाजश्च कृतः सतं सतं गतिः सर्वदर्शी विमुक्तात्मा सर्वज्ञ ज्ञानमुत्तमम् सुव्रतः सुखमः सूक्ष्मा सुहस सुखद सुहत् मनोहर जितक्रोधा वीरबाहु विदारणः स्वप्न सर्वेशव्यापी नेकात्मनेककर्मकूत् वच्छरो वच्छलो वच्छी रत्नगर्भो धनेश्वरः धर्म कुद्धर्म कुद्धर्मी सदसत्तखरमक्षरम् अविज्ञाता सहस्रांशु विधाता कुतलक्षणः गभस्तिनिशे स्वस्त सिंहभूतः महेश्वरः। आदिदेवो महादेवो देवसो देवभूद्गुरुः। उत्तरो गोपति गुप्ता ज्ञानः गम्यः पुरातनः। शरीरभूद्भोक्ता कपीन्द्रो भूरि दक्षिणः। सोमपः उत सोमः पुरजितः पुरुषोत्तमः। विनयो जय सत्यसन्धो दासः सात्वत्वं पतिः। जीवः विनयता साखी मुकुन्द मितविक्रमः। अम्भोनिधिरात्मा महादधिसन्तकः। अर्चो महाहर्ष शोभाभ्यजितमितं प्रमोदनः। आनन्दनन्द नन्द सत्यधर्मा त्रिविक्रमः। महर्षि कपिलाचार्य कृतज्ञ मेदिनीपतिः। त्रिपदस्त्रिदशदक्षो महाशृङ्गः कृतं कृत। महावराहो गोविन्द सुसेन कनकागदी। गोह्य गभीर गहन गुप्तश्चक्र गदाधरः। वेद शृङ्गजित कृष्ण दृढ संकर्षणच्युतः। वरुणः वारुण वृक्ष पुष्परक्ष महामनाः। भगवान् भगवानन्दी वनमाली हलायुधः। आदित्य ज्योतिरादित्य सहिष्णु गतिसत्तमः। स्वधन्वाखण्ड परशु दारुण द्रविणप्रदः। दीप्सुक् सर्वदुग्व्यासो वाचस्पतिर्निजः। त्रिसामा सामगशामः निर्वाण भेषज भिषक्। संन्यास संकृच्छामः सन्तो निष्ठः सन्ति परायणः। शुभांग शान्तिदस्रष्टा कुमुद कुबलेशयः। गोहितो गोपति गुप्ता वृष वृक्ष वृषप्रियः। अनिवर्ति निवृत्तात्मा संक्षिप्त खेमखुच्छिवः। श्रीवत्स श्रीवक्ष श्रीवास श्रीपति श्रीमतंबरः। श्रीदश्रिय श्रीनिवास श्रीनिधि श्रीविभावनः। श्रीधर श्रीकर श्रेय श्रीमालोकत्रयाश्रयः। सत्त्वशृङ्ग सतानन्दो नन्दी ज्योति गणेश्वरः। विजितात्मा विधेयात्मा संकीर्तछिन्न संशयः। उद्दीन्न सर्वचक्षु अनिशस्वस्ततस्थिरः। भूषय भूषण भूत्री विश्वशोकशोकनाशनः। अर्चिष्मान चितकुम्भ विशुद्धात्मा विशोधनः। अनिरुद्ध प्रतिरथ प्रद्युम्नमितविक्रमः। कालनिमिहावीर सूरीशोरः जनेश्वरः। तिलोकात्मा तिलेकेश केशव केशा हरिः। कामदेव कामपाल कामकान्तः कृतागमः। अनिदेश वापु विष्णोर्वीरोऽनन्तो धनञ्जयः। ब्रह्मण्य ब्रह्मकृद् ब्रह्मा ब्रह्मा ब्रह्म विवर्धनः। ब्रह्मविद् ब्राह्मण ब्रह्मी ब्रह्मज्ञ ब्राह्मणप्रियः। महाकर्मो महाकर्मा महातेजा महारगः। महाकृत महायज्वा महायज्ञ महाहविः। स्तभ्य स्तभ्य प्रियश्रुत श्रुति श्रुत रणप्रियः। पुण्यः पुरहिता पुण्य पुण्यकीर्तिरनामयः। मनोजवस्तीर्थकरो वसुरेता वसुप्रदः। वसुप्रदा वासुदेवो वसु वसुमनाहविः। सद्गति सत्कृति सत्ता सद्बुद्धि सत्परायणः। शूरशैनो यदुश्रेष्ठ श्रीनिवास श्यामुनः। भूतवास वासुदेव सर्वसुनिलो नलः। दर्पः द्रौपद दृप्त दुन्धर पराजितः। विश्वमूर्ति महामूर्ति दीप्तिमूर्तिरमूर्तिमान् अनेकमूर्तिरव्यक्त शतमूर्ति शताननः एकः नैकः सबकङ्किं यत्त तत्पद मनुततं मनुतमं लोकबन्धुर्लोकनाथ माधव भक्तवत्सलः सुवर्णवर्णो हेमाङ्गो वारङ्गश्चन्दनागदी वीरः विषमशून्य भूतस्थिरश्चलश्चलः अमानी मानदो मान्य लोकस्वामीति लोकधू सुमेधा मेधोजो धन्य सत्यमेधाधराधरः तेजो वृषद्युतिधर सर्वशस्त्रभुतम्बरः प्रग्रहो निग्रहो व्याघ्रो नेकशृङ्गदागजः चतुर्मूर्तिश्चतुर्बाहु चतुर्बाहुश्चतुर्गतिः चतुरात्मा चतुर्भावश्चतुर्वेद वेदकपात् समावर्तो निवृतात्मा दुर्जय दुरतिक्रमः दुर्लभ दुर्गम दुर्ग दूरावासु दुरारिहा शोभाङ्ग लोकसारङ्ग सुतत्वसन्तृबद्धनः इन्द्रकर्मा महाकर्मा कुतः कर्मा कृतागमः। उद्धव सुन्दर सुन्दर रत्ननाभ सुलोचनः अर्को वाजसन शृङ्गी जयन्त सर्वविजयी सुवर्ण बिन्दु रक्ष्यभ्य सर्ववागीश्वरेश्वरः महाहर्तो महागर्तो महाभूतमानिधिः कुमुदः कुन्दर कुन्दः पर्जन पावनो नीलः अमृताशुमृतवापुष सर्वज्ञ सर्वतोमुखः सुलभः सुपतः सिद्धि शत्रुतापनः नैग्रो दुम्बर शस्त्र चाणुरन्ध्र निषूदनः सहस्राचित सप्तजिह्वा सप्तेधा सप्तवाहनः अमृतरणहोचिन्त भयकृद्भयनाशनः अनुबृहत्कुशस्थूल भूणभूनि गुणमहान् अद्भुतस्वधुतश्वास प्रभ्रांशुवर्षवर्धनः भारभूतयोगी योगी स सर्वकामदः आश्रम श्रामण क्षेम सुपन्न वायुवाहनः धनुर्धरो धनुर्वेदो दण्डो दमयिता दमः अपराजिता सर्वशः नियता नियम यमः सत्यवान् सत्तिक सत्य सत्य धर्म परायणः अभिप्राय प्रियागृह प्रियकृत प्रीतिवर्धनः विहाय सद्गति ज्योति सुरुचि हृद्भुभुः रविरोचन सूर्य सविता रविरोचनः अनंत हृद्भुद्भोक्ता सुखदो नैकजोग्रजः अनिर्भिन्न सदामर्षि लोकाधीष्टमान मानदभूतः सना सना सनतन कपिलः कपिलः प्रियः स्वस्तिद स्वस्तकृस्वस्ति स्वस्तिभूत स्वस्ति दक्षिणः अरद्रकुण्डलचक्री विक्रमूर्चित शासनः शब्दतिग शब्दशः शिशिर सर्वरीकरः अक्रूरपेशल दक्ष दक्षिण खेमिनावरः विदतम वीतभयः पुण्यश्रवणकीर्तनः उत्तरण दुष्कत्रिहा पुण्यदुःस्वप्ननाशनः वीरः रक्षण सन्तो जीवनः पर्यवस्थितः अनन्तरूपनन्तश्री जितमन्यो भयापहः चतुरस्रो गभीरात्मा विदेशो विदशो दिशः अनादिभूर्भुवो लक्ष्मी सुवीरो रुचिराङ्गदः। जननो जन्म जन्मादि भीमः भीमः पराक्रमः। आधार निरोधाता कृष्णहर्ष प्रजागरः। ऊर्ध्वग सप्तचारः प्राणदः प्राणवप्रणः। प्रमाण प्राणनिलयः प्राणभूत प्राणजीवनः। तत्त्व तत्त्व विदेकात्मा जन्म मूर्ति जरातिगः। भूर्भुवस्वरस्तरोस्तारः सविता प्रपितामहः। यज्ञ यज्ञपति यज्ञ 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 वाहनः। यज्ञभुद् यज्ञकृद्यज्ञी यज्ञभुव्यज्ञ साधनः। यज्ञन्तकृद्यज्ञगुह्यम् अन्नामन्नाद एव च। यात्मयोनि स्वयं जात वैखानसमगायनः। देवकी नन्दन षष्ठा इति स पापनाशनः। शङ्खभुन्नन्दकी चक्री सारङ्गधन्वा गदाधरः। रथङ्गपाणि रक्ष्यव्यः सर्वप्रहरणायुधः। शङ्खभुन्नन्दकी चक्री सारङ्गधन्वा गदाधरः। रथङ्गपाणि रक्ष्यव्यः सर्वप्रहरणायुधः सर्वप्रहरणायुधः। ॐ नमः इति। ॐ श्रीकृष्णार्पणमस्तु।